देवीनारायणीयं दशकं 25 महासरस्वती अवतारः शुम्भादिपदम्। अतामराशत्रुविनाशतृप्ताः श्चिराय भक्त्या भवतीं भजन्तः मन्दीभवद्भक्तिहृदक्रमेण पुनश्च दैत्याभिभवं समीयुः। शुम्भो निशुम्भश्च सहोदरौ स्वै प्रसादितात् पद्मभवात्तपोभिः स्त्रीमात्रवद्य त्वमवाप्य देवान् जित्वा रणेद्यूषतुरैन्द्रलोकम्। भ्रष्टश्रियस्ते तु गुरूपदेशात् धिमाद्रिमाप्ता नुनुवोऽसुरास्त्वाम् तेषां पुरश्चाद्रिसुता विरासीत् स्नातुं गता सा किल देवनद्याम्। तद्देहकोशात् त्वमजा प्रजाता यतः प्रसिद्धा खलु कौशिकीति महासरस्वत्यभिधां ददाना त्वं राजसी शक्तिरितीर्यसे च। हिमाद्रिशृङ्गेषु मनोहराङ्गीं सिंहादिरूढा मृदुगानलोला श्रोत्राणि नेत्राण्यपि देहबाजां चकर्षिताष्टादश बाहुयुक्ता। विज्ञाय शुम्भ किल दूतवाक्यात् त्वां मोहनाङ्गीं दयितां चिकीर्षुः त्वदन्तिके प्रेषयति स्म दूतान् एकैकशः स्निग्धवचो विलासान्। त्वां प्राप्यते कालिकया समेताम् एकैकशः शुम्भगुणान् प्रभाष्य पत्नीं भवास्येति कृतोपदेशाः तत्प्रातिकूल्यात् कुपिता बभूवुः। शुम्भाज्ञया धूम्रविलोचनाख्यो रणोद्यतः कालिकया हतोऽभूत् चण्डं च मुण्डं च निहत्य काली त्वत्फालजातद्रुधिरं पपौ च। चामुण्डिकेति प्रतिता ततः सा त्वां रक्तबीजोद्धयुयुत्सुराप यद्रक्तबिन्दूद्भवरक्तबीज सङ्घैर्जगद्वाप्तमभूतशेषम्। ब्रह्मेन्द्रपाश्यादिकदेवशक्ति कोट्योरणं चक्रुररातिसङ्गैः तत्सङ्गरं वर्णयितुं न शक्तः सहस्रजिह्वोऽपि पुनः किमन्ये। रणेति घोरे विवृताननासा काली स्वजिह्वां खलु चालयन्ती त्वच्चस्त्रकृता किल रक्तबीज रक्तं पपौ गर्जनभीतदैत्या। त्वया निशुम्भस्य शिरो निकृत्तं शुम्भस्य तत्कालिकयापि चान्ते अन्ये सुरास्त्वां शिरसा प्रणम्य पातालमापोस्त्वदनुग्रहेण। हतेषु देवा रिपुषु प्रणम्य त्वां तुष्टुवो स्वर्गमगुः पुनश्च ते पूर्ववद्यज्ञहविर्हरन्तो भूमाववर्षन् जगृपुश्च मर्त्याः। मातर्मदीये हृदि सन्ति दम्भ
दर्पाभिमानाद्यसुराबलिष्टाः निहत्य तान् देह्य भयं सुखं च त्वमेव माता मम ते नमोऽस्तु। श्रीमात्रे नमः।